नारायणायेतं विश्वं रामनारायणं कृष्णदामोदरं वासुदेवं श्रीधरं माधवं गोपिकावल्लभं जानकी राम हरे राम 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 हरे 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 कृष्ण कृष्ण हरे हरे पावना सद्गुरु परित मोर्या रे बापा मोर्या रे मोर्या. आता ते हळदपते नमः माल्यादि सुगन्धद्रव्यं समर्पयामि सिन्दूरं समर्पयामि पवित्रं समर्पयामि. समर्पयामि. पायाला पण लावायचं. सौभाग्यद्रव्यं समर्पयामि श्रीमन्महागणाधिपतये नमः. महागणाधिपतये नमः. प्रार्थना पूर्णस्करोमि. श्रीमन्महागणाधिपतये श्रीमन्महागणाधिपतये नमः. नाम उमा महेश्वर देवता प्रियंदाम पाठ्यम समर्पयामि अर्घ्यं समर्पयामि आचमनि.